तस्य तञ्जनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मो प्रतापवान् तस्य सञ्जनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मो प्रतापवान् तस्य सञ्जनयन् हर्षम् तस्य सञ्जनयन् हर्षम् तस्य सञ्जनयन् हर्षम् सञ्जनयन् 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 हर्षम् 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 तस्य सञ्जनयन् हर्षम् तस्य सञ्जनयन् हर्षम् तस्य सञ्जनयन् हर्षम् कुरु वृद्धः पितामहः कुरु वृद्धः पितामहः कुरु वृद्धः पितामहः कुरु वृद्ध कुरु वृद्ध कुरु वृद्ध पितामहः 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 कुरु वृद्धः पितामहः कुरु वृद्धः पितामहः कुरु वृद्धः पितामहः तस्य सञ्जनयन् हर्षम् कुरु वृद्धः पितामहः तस्य सञ्जनयन् हर्षम् कुरु वृद्धः पितामहः तस्य सञ्जनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः सिंहनादं विनद्योच्चैः सिंहनादं विनद्योच्चैः सिंहनादं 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 विनद्योच्चैः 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 सिंहनादं विनद्योच्चैः सिंहनादं विनद्योच्चैः सिंहनादं विनद्योच्चैः शङ्खं दद्मो प्रतापवान् शङ्खं दद्मो प्रतापवान् शङ्खं दद्मो प्रतापवान् शङ्खं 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 दद्मो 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 प्रतापवान् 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 शङ्खं दद्मो प्रतापवान् शङ्खं दद्मो प्रतापवान् शङ्खं दद्मो प्रतापवान् सिंहनादं विनद्योच्चैः शङ्खं दद्मो प्रतापवान् सिंहनादं विनद्योच्चैः शङ्खं दद्मो प्रतापवान् तस्य सञ्जनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मो प्रतापवान् तस्य सञ्जनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः शङ्खं दद्मो प्रतापवान्।